हरि बोला, हरि हरि बोला, हरि हरि बोला। यो नमः हरिः ओम ओम आनो भद्राः देवानो यथा सादामित ब्रोधे आसन्नवरायवो रक्षेतारो दिवे दिवे देवानां भद्रास मातर्रुजोयतां देवानाकोरातिरभिनो निवर्ततां देवानाको सख्यमुपसे देवा वयं देवान आयुः प्रतिरन् जीवसे तान पूर्वयानि विदा होमहे वयं भगं मित्रमासुतो मायो भुवस्तादसुवेन शृण्वन्तं हृष्ण्यायो वम् तमीशानो जगतसस्तो वृष्णिमातरः हरि बोला, हरि हरि बोला, हरि हरि बोला। विदधे सोऽयगमायः अग्निजौहामानवः शोरचक्षसो विशुवेनो पश्येमाक्षरबीजजतराः स्थिरैरङ्गैस्तुष्टुवाग्नुसस्तानो वीर्यसेमहि देवहितं यदायोः शतमिन्नो शरदो अन्तिदेवायत्राय सरसतनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीरिषत यर्गन्तोः आदितिर्जोरादितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा आदितिर्पञ्चयन आदितिर्जातमादितिर्जालितुवम् योः शान्तिरन्तरिक्षतो नो अभय कुर शन्नः कुर प्रजाभ्यो भयं नः वासुभ्यः पुनस्त्वादित्या रुद्रा वशवः समिन्नयमानस्य कामाः। ॐ हरिः ॐ